दुःस्वप्ननाशन सूर्यस्तुतिः। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदिस्वच्छ, अष्टमं च विभावसुः, नवमं दिनकृतप्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशैतानि नामानि प्रातःकाले पठेन्नरः, दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदिस्वच्छ, अष्टमं च विभावसुः, नवमं दिनकृतप्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशैतानि नामानि प्रातःकाले पठेन्नरः, दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदिस्वच्छ, अष्टमं च विभावसुः, नवमं दिनकृतप्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशैतानि नामानि प्रातःकाले पठेन्नरः, दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदिस्वच्छ, अष्टमं च विभावसुः, नवमं दिनकृतप्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशैतानि नामानि प्रातःकाले पठेन्नरः, दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदिस्वच्छ, अष्टमं च विभावसुः, नवमं दिनकृतप्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशैतानि नामानि प्रातःकाले पठेन्नरः, दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदिस्वच्छ, अष्टमं च विभावसुः, नवमं दिनकृतप्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च, द्वादशैतानि नामानि प्रातःकाले पठेन्नरः, दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदिस्वच्छ, अष्टमं च विभावसुः,
नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशैतानि नामानि प्रातःकाले पठेन्नरः दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदिस्वच्छ अष्टमं च विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशैतानि नामानि प्रातःकाले पठेन्नरः दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदिस्वच्छ अष्टमं च विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशैतानि नामानि प्रातःकाले पठेन्नरः दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदिस्वच्छ अष्टमं च विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशैतानि नामानि प्रातःकाले पठेन्नरः दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदिस्वच्छ अष्टमं च विभावसुः नवमं दिनकृतप्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशैतानि नामानि प्रातःकाले पठेन्नरः दुःस्वप्ननाशनं सद्यः सर्वसिद्धिप्रजायते इति दुःस्वप्ननाशन सूर्यस्तुतिः सम्पूर्णम्।